भक्ति धारे यू चैनल के स्वागत नमस्ते स्तु श्री श्रीपीठे सुर पूजि शंख चक्र गदा हस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढ़े कोलासुर भयंकरी सर्व पापा हरे देवी महालक्ष्मी नमोऽस्तु ते नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्र गदाहस्ते महालक्ष्मि नमोऽस्तु ते नमस्ते गरुडारूढे कोलासुर भयङ्करी सर्वपापहरे देवी महालक्ष्मि नमोऽस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करी सर्वदुःख हरे देवी महालक्ष्मि नमोस्तु ते सर्वज्ञे सर्व वरदे सर्वदुष्ट भयङ्करी सर्वदुःख हरे देवी महालक्ष्मि नमोऽस्तु ते सर्व युक्ति प्रदे देवि उक्ति मुक्ति प्रदायिनी मन्त्रमूर्ते सदा देवी लक्ष्मि नमोऽस्तु ते आद्यन्तरहिते देवी आदिशक्ति महेश्वरी योगज्ञे योगसम्भूते महालक्ष्मी नमोऽस्तु ते महालक्ष्मि नमोस्तु ते महालक्ष्मि नमोऽस्तु ते, ते। आद्यन्तरहिते देवि आदिशक्ति महेश्वरि योगज्ञेयोगसम्भूते महालक्ष्मी नमोऽस्तु ते स्थूलसूक्ष्म महारौदे महाशक्ति महोदरे महापापा हरे देवी ಮಹಾಲಕ್ಷ್ಮಿ ನಮಸ್ತು सरी कामो सरी नमस्ते स्तु नमस्ते स्तु नमस्ते नमस्ते लोकनायकी लोकनायकी नमस्ते स्तु नमस्ते स्तु महालक्ष्मी महालक्ष्मी पादिमा पादिमा शरणा शरणा प्रदोष काले नाथो सिद्धनामात्रा पूजा चक्रिके ಓಂ ಪ್ರಕೃತ್ಯ यज्ञ में नमः लक्ष्मी नमः सिंचा पुष्टाये नमः विवाह वर्जये नमः आरिष्के नमः देश्के नमः देवता नमः भूसुदाय नमः भूसुदाय शिखर नमः कमला नमः कांता नमः कामाशे नमः कमलाशंभवा नमः अनंत सहम्ये नमः प्रभाव नमः बुद्धना नमः नारायणे नमः देवता पुष्पारे नमः त्रास रघ श्री महालक्ष्मी नमः नारायणा पूजां समस्व यामि धूपं आग्रपायामि

क्यूं आवेश करोगे इश्वरमंद दादों सुबेराजा इश्वराया स्माराजा यन्मा दो दादों स्पर्श रोग दो दादों एज प्रदीप्ता अस्त प्रतिदिन लस्य अपरस्य महेश्वर ही सांगाये सागिदाये दुर्वाराये सर्वालंकार गुजदाये एवं महान श्वेमा

So uhm, uuuh. ಲಕ್ಷ್ಮಿ ನಮೋಸ್ತು ಈ ವಿಡಿಯೋ ನಿಮಗೆ ಇಷ್ಟ ಲೈಕ್ ಮಾಡಿ ಶೇರ್ ಮಾಡಿ ನಮ್ಮ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ